आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची
आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी
आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी
आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची
आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः स्वकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव समरमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी
आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्ची आस्तां तव समरमस्तु समस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति
दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरीशः श्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी